इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचिका निधिः तिवारी। आदौ मुख्यवार्ताः। प्रधानमन्त्रिणा नरेन्द्रमोदिनोक्तं यत् एकविंशतिशताब्द्याः आवश्यकतां पूरयितुं प्रशासनं देशस्य शिक्षाव्यवस्थाम् आधुनिकीकरोतीति। भारतेन संयुक्तराष्ट्रे पहलगामातङ्क्याक्रमणं निध्याय पाकिस्तानं कट्वालोचितम्। उक्तं च यत् पाकिस्तानं वैश्विकम् आतङ्कवादं प्रेरयद् दुष्टराज्यत्वेन इति गण्यते। प्रधानमन्त्री नरेन्द्रमोदी कनाडादेशस्य नवनिर्वाचिताय प्रधानमन्त्रिपदाय मार्क कार्नी इत्येतस्मै वर्धापनानि प्रदत्तवान्। उत्तराखण्डराज्ये श्वः अक्षयतृतीयायाः शुभपर्वणि गंगोत्री यमुनोत्री इत्येतयोः धाम्नोः कपाटं श्रद्धावनतेभ्यः जनेभ्यः उद्घाटयिष्यते। अपि च IPL इत्येतस्यां क्रिकेट स्पर्धा मालिकायाम् अद्य डेल्ही कैपिटल्स कोलकाता नाइट राइडर्स दलयोर्मध्ये द्वन्द्वं भविष्यति। अथ वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्रमोदी अद्य नवदिल्ल्यां स्वनिजावासे रक्षामन्त्रिणा राजनाथसिंहेन, राष्ट्रिय सुरक्षा परामर्शकेन अजीत डोभालेन अथ च सैन्यप्रमुखेण अनिल चौहानेन तिसृणां सेनानां च प्रमुखैः सह एकम् उपवेशनं समनुष्ठितवान्। इदम् उपवेशनं पहलगामे आतङ्कवादाक्रमणमभिलक्ष्य समाचरितम्। प्रधानमन्त्रिणा नरेन्द्रमोदिना उक्तं यत् एकविंशतिशताब्द्याः आवश्यकतां पूरयितुं प्रशासनं देशस्य शिक्षाव्यवस्थायाः आधुनिकीकरणं कुर्वदस्तीति। असौ इत्यपि कथितवान् यत् केन्द्रेण देशस्य प्रत्येकस्य छात्रस्य कृते विश्वस्तरीय ज्ञानम् आनीयते। अद्य नवदिल्ल्यां भारतमण्डपम् इत्यत्र प्रशासनस्य, शैक्षणिकस्य, उद्योगस्य, नवान्वेषकाणां च नेतॄन् सम्मिल्य प्रथमप्रकारकस्य व्यूहात्मक सम्मेलनस्य युग्म इत्याख्यं सम्मेलनम् अभिसम्बोधयन् श्रीमोदी एतत् सर्वम् उक्तवान्। अनेनोक्तं यत् देशस्य भविष्यं तस्य युवसमूहस्य साहाय्येन अवलम्बितमस्ति। अत एव भारतस्य उज्ज्वल भविष्यस्य कृते तान् यूनः सज्जीकर्तुं महत्वपूर्णमस्ति। प्रधानमन्त्री अग्रे अवदत् यत् नूतन शिक्षानीतिः देशे परिवर्तनाय प्रेरयति। अपि च प्रतिभायाः, स्वभावस्य, प्रौद्योगिक्याः च त्रिमूर्तिः भारतस्य भविष्यं परिवर्तयिष्यतीति। साथियों, टैलेंट, टेम्परामेंट और टेक्नोलॉजी की ट्रिनिटी ही भारत के भविष्य को ट्रांसफॉर्म करेगी। इसके लिए हम भारत के बच्चों को बचपन में ही जरूरी एक्सपोजर दे रहे हैं। श्रीमोदिना प्रतिपादितं यत् भारतस्य विश्वविद्यालय परिसराः गतिशील केन्द्रत्वेन उदीयमानाः वर्तन्ते। अमुना भणितं यत् एकं राष्ट्रम् एका सदस्यता इति विश्वस्तरीय ज्ञानं प्रत्येकस्मै विद्यार्थिने सुगम्यं विनिर्माति। प्रधानमन्त्रिणा अग्रे निगदितं यत् प्रशासनं मेक AI इन इंडिया इत्येतस्य दृक्पातस्य लक्ष्ये कार्यं निष्पादयति। हम मेक AI इन इंडिया इसके विजन पर काम कर रहे हैं और हमारा उद्देश्य है मेक AI वर्क फॉर इंडिया। इस बार के बजट में हमने IIT में सीटों की संख्या और कैपेसिटी बढ़ाने का निर्णय लिया है। समायोजितस्य अस्य सम्मेलनस्य उद्देश्यं भारतस्य नवाचार पारिस्थितिक प्रणाल्यां बृहत्तमे स्तरे स्वायत्त निवेशाय प्रेरणाप्रदानम् अथ च आगामिनि प्राविधिक्याम् अनुसन्धानेन व्यावसायीकरणे तीव्रतायाः आगमनमिति वर्तते। भारतेन संयुक्त राष्ट्रे पहलगामातङ्क्याक्रमणविषयः दृढतया उत्थापितः। तथा च आतङ्कवादिनां कृते प्रशिक्षणं, वित्तपोषणं च कर्तुं पाकिस्तानस्य एकस्य मन्त्रिणः स्वीकारोक्तिः अपि उल्लिखिता। संयुक्त राष्ट्रे भारतस्य उपस्थायी प्रतिनिधिः योजना पटेलः पाकिस्तानस्य रक्षामन्त्रिणः ख्वाजा आसिफ इत्येतस्य सद्य एव प्रदत्तं साक्षात्कारं प्रदर्शयन्ती अवदत् यत् पाकिस्तानस्य रक्षामन्त्रिणं सर्वेऽपि श्रुतवन्तः यत् आतङ्कवादी संघटनानां कृते समर्थनस्य, प्रशिक्षणस्य, वित्तपोषणस्य च पाकिस्तानस्य व्यवहारस्य विषये च सम्पूर्ण विश्वं श्रुतवत्। सा इत्यपि अवदत् यत् मुक्तकण्ठेन स्वीकृता इयं स्वीकारोक्तिः कस्मैश्चिदपि आश्चर्यं न जनयति। एवं च
पाकिस्तान वैश्विकम् आतंकवादं प्रेरयत् अथ च क्षेत्रम् अस्थिरं कुर्वत् दुष्टराज्यत्वेन दुष्टदेशत्वेन इति गण्यते। राजदूतः पटेलः अपि पाकिस्तानस्य आलोचनां कृतवती यत् पाकिस्तानदेशः भारतस्य विरुद्धं निराधारारोपस्य आरोपणाय दुष्प्रचारस्य च वैश्विकमञ्चस्य अस्य दुरुपयोगाय आलोचनाम् अपि कृतवती। प्रियाः श्रोतारः, संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ च न्यूस् ऑन एआईआर इति चलदूरभाषीय तन्त्रांशे अपि समुपलब्धो भविष्यति। उत्तराखण्ड राज्ये श्वः अक्षय तृतीयायाः शुभपर्वणि गंगोत्री यमुनोत्री इत्येतयोः धाम्नोः कपाटं श्रद्धावनतेभ्यः जनेभ्यः उद्घाटयिष्यते। अनेन साकमेव आधिकारिकरूपेण 25,200तमवर्षीया चारधाम इत्याख्या यात्रा समारप्स्यते। अपरत्र आकाशवाणी 25,200तमवर्षीयायाः चारधाम यात्रायाः उद्घाटनस्य सजव प्रसारणं करिष्यति। गंगोत्री धाम्नः उद्घाटनस्य प्रत्यक्ष प्रसारणं श्वः प्रातः 10:वादनतः 11:पर्यन्तं भविष्यति। तत्रैव यमुनोत्री धाम्नः प्रत्यक्ष प्रसारणं प्रातः 11:30वादनतः 12:30पर्यन्तं भविष्यति। केदारनाथ धाम्नः उद्घाटनस्य प्रत्यक्ष प्रसारणं मई मासस्य 2 दिनाङ्के प्रातः 6 उपलभ्यते। आकाशवाण्याः इन्द्रप्रस्थ FM गोल्ड आराधना वाहिनीषु अपि च न्यूस् ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि प्रत्यक्ष प्रसारणम् उपलभ्यते। दिल्ली मन्त्रिमण्डलेन अद्य राष्ट्रिय राजधान्यां स्वायत्त सर्वकारीय विद्यालयोः शुल्कस्य विनियमनार्थं प्रारूप विधेयकम् एकम् अनुमोदितम्। विद्यालयस्य शुल्कस्य अत्यधिकवृद्धेः विषये अभिभावकेषु वर्धमानायाः निराशायाः प्रतिक्रियारूपेण अयं निर्णयः निर्णीतः। नवदिल्ल्यां सञ्चारमाध्यमान् सम्बोधयन्ती मुख्यमन्त्री रेखा गुप्ता अवदत् यत् दिल्ली प्रशासनं जनानां विशेषतः छात्राणां तेषां मातृपितॄणां च कृते आश्वासनम् आनेतुम् ऐतिहासिकं निर्णयं गृहीतवत्। अनया प्रतिपादितं यत् प्रथमवारं दिल्ली प्रशासनेन एतादृशं विस्तृतदोषरहितं च विधेयकं रचितमस्तीति। श्रीमती गुप्ता अवदत् यत् विधेयकं दिल्लीनगरस्य सर्वेषु विद्यालयेषु साहाय्यप्राप्तानुदानरहित स्वायत्त संस्थाभिः सह शुल्कनिर्धारणार्थं सम्पूर्णानि मार्गदर्शकानि प्रक्रियाः च निरूपयति। आज ड्राफ्ट बिल हमने कैबिनेट में पास किया है जो कि दिल्ली के सभी स्कूलों में वेदर दैट इज एडेड, नॉन एडेड, प्राइवेट और हर प्रकार के स्कूल, दिल्ली के 1677 स्कूल जो प्राइवेट स्कूल्स हैं उनमें फीस को लेकर के पूरा का पूरा गाइडलाइन, पूरा प्रोसीजर तय करेगा। और पहली बार इतिहास में दिल्ली सरकार के द्वारा ऐसा बिल बनाया जा रहा है जो कि अपने आप में फुल प्रूफ है। पहलगामे दुरापादिते क्रूरातङ्क्याक्रमणस्य अनन्तरं राज्यसभायां विपक्षस्य नेता मल्लिकार्जुन खर्गे इत्येषः लोकसभायां विपक्षस्य नेता राहुलगान्धी च संसदः विशिष्टस्य सत्रस्य आह्वानं कृतवन्तौ। प्रधानमन्त्रिणं नरेन्द्रमोदिनं प्रति भिन्नपत्रेषु उभौ नेतारौ आग्रहं कृतवन्तौ यत् राष्ट्रियैकतां संकल्पं च प्रदर्शयितुं शीघ्रमेव द्वयोः सदनयोः विशेषसत्रं समाहूतव्यम्। श्री खर्गे इत्ययम् अवदत् यत् यस्मिन् काले एकता अत्यावश्यकी वर्तते तावत् तस्मिन् काले निर्दोष नागरिकाणामुपरि आक्रमणस्य अनन्तरं राष्ट्रस्य सामूहिकेच्छायाः शक्तेः अभिव्यक्तिः भविष्यति। कनाडादेशे सञ्जाते मतदाने मार्कानी इत्येतस्य नेतृत्वयुतेन लिबरल पार्टी इत्येतत् दलं विजितम्। प्रधानमन्त्री नरेन्द्रमोदी विजिताय मार्कानी इत्येतस्मै कनाडादेशस्य प्रधानमन्त्रीपदाय चयनिते सति वर्धापनानि प्रदत्तवान्। IPL इत्येतस्यां क्रिकेट स्पर्धा मालिकायाम् अद्य सायंकाले 7:30 नवदिल्ल्याः अरुण जेटली क्रीडाङ्गणे डेल्ही कैपिटल्स कोलकाता नाइट राइडर्स दलयोर्मध्ये द्वन्द्वं भविष्यति। तत्रैव महिलानाम् एकदिवसीया अन्ताराष्ट्रिय त्रिकोणीय क्रिकेट स्पर्धा श्रृंखलायां कोलम्बोनगरे अद्य भारतीय महिलावृन्दं दक्षिणाफ्रिकादलं 15 धावनाङ्कैः पराभूय निरन्तरं द्वितीयं विजयं समधिगतवत्। इति वार्ताः।